हेलो दोस्तों, आप सभी लोग का हमारे YouTube channel Shri दर्शन पर एक बार फिर से स्वागत और अभिनंदन है। आज मैं दुर्गा वर्मा आप लोगों के साथ दुर्गा सतनाम स्तोत्र का पाठ करने जा रही हूँ। इससे पहले आपने हमारे चैनल को सब्सक्राइब नहीं किया है तो please subscribe, like, share, comment ज़रूर करें। आइए स्रोत को प्रारंभ करते हैं। ओम श्री गणेशाय नमः। ओम श्री गुरुवे नमः। ओम श्री दुर्गायै नमः। श्री दुर्गाष्टोत्तर सतनाम स्तोत्रम्। ईश्वर उवाच। सतनाम प्रवक्ष्यामि शृणुष्व कमलानने, यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती साध्वी भवप्रीता भवानी भवमोचनी, आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी, पिनाकधारिणी चित्रा चन्द्रघण्टा महातपा, मनोबुद्धिरहङ्कारा चित्तरूपा चिताचितिः, सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी, अनन्ता भावनी भाव्या भव्या भव्या सदा गतिः। साम्भवी देवमाता च चिन्तारत्नप्रिया सदा, सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी, अपर्णानेकवर्णां च पाटला पाटलावती, पट्टाम्बरपरिधाना कमलञ्जीररञ्जिनी, अमेयविक्रमा क्रूरा सुन्दरी सुरसुन्दरी, वनदुर्गा च मातङ्गी मतङ्गमुनिपूजिता, ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा, चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः, बिम्लोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा, बहुला बहुलप्रेमा सर्ववाहन वाहना, निशुम्भशुम्भहनिनी महिषासुरमर्दिनी, मधुकैटभहन्त्री च चण्डमुण्डविनाशिनी, सर्वासुरविनाशा च सर्वदानवघातिनी, सर्वशास्त्रमयी सत्या सर्वशास्त्रधारिणी तथा, अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणी, कुमारी चैककन्या च किशोरी युवती यतिः, अप्रौढ चैव प्रौढा च वृद्धमाता बलप्रदा, महोदरी मुक्तकेशी घोररूपा महाबला, अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी, नारायणी भद्रकाली विष्णुमाया जलोदरी, शिवदूती कराली च अनन्ता परमेश्वरी, कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी, य इदं प्रपठे नित्यं दुर्गा नाम शताष्टकं न साध्यं विद्यते देवी त्रिषु लोकेषु पार्वती। धनं धान्यं सुतं जयां हयं हस्तिनमेव च। चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीम्। कुमारीं पूजयित्वां तु ध्यात्वा देवीं सुरेश्वरी। पूज्येत परया भक्त्या पठेन नाम शताष्टकं तस्य सिद्धिर्भवेद् देवी सर्वैः सुरवरैरपि। राजानो दासतां यान्ति राजश्रियं वाप्नुयात्। गुरुचनालक्तककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धारयते पुरारिः। भौमावश्यानिशामग्रे चन्द्रे सत्यभिषां गते विलिख्य प्रपठेत् स्तोत्रं सपठेत् सम्पदाप्रदम्। इति श्रीविश्वसारतन्त्रे दुर्गाष्टोत्तरशतनामस्तोत्रं समाप्तम्।